दिने स्वानंदवासिने नित्यं ब्रह्मणस्पतये नमः। नमस्ते शारदे देवी काश्मीरपुरवासिनी त्वामहं प्रार्थये नित्यं विद्यादानं च देहि मे। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। येन अक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। शिक्षा शिक्षा इति एकं वेदांगं। षट् अंगानि सन्ति वेदस्य। तेषु प्रधानम् एकम् अंगं शिक्षा इति। शिक्षायाः सामान्यतया स्वरूपं भवति यथा तैत्तिरीय उपनिषदि शृणुमः। वर्णः स्वरः मात्रा बलं साम संतानः एते षट् अंशाः प्रधानतया यत्र विचार्यन्ते सा शिक्षा। शिक्षा इति वेदस्य घ्राणेन्द्रियम् इति महर्षिः पाणिनिः स्वशिक्षायां नाम इदानीं या पठ्यमाना अस्ति तत्रैव अग्रे वदति। शिक्षाघ्राणं तु वेदस्य। वेदाध्ययन संप्रदाये अंगैः सह वेदानाम् अध्ययनम् इति अस्ति। तत्र तु शाखाध्ययनं भवति। वेदस्य चत्वारः प्रधानभेदाः ऋग्वेदः यजुर्वेदः सामवेदः अथर्ववेदः इति। तत्र प्रत्येकस्य वेदस्य शाखाः अपि सन्ति। ऋग्वेदस्य 21 संख्याकाः शाखाः सन्ति। यजुर्वेदस्य 100 शताधिक एका शाखा इति। सामवेदस्य 1000 शाखाः अथर्ववेदस्य 9 शाखाः इति सामान्यतया। तत्र संख्याविषये अपि इदमित्थतया नास्ति। अन्यान्यग्रन्थेषु अन्यान्यवचनानि दृश्यन्ते। वर्तमाने काले तु 10, 9, 12 शाखाः एव सन्ति इति वक्तव्यम्। एका शाखा इदानीम् अस्ति इत्यस्य तात्पर्यम् अध्ययनम् अनुष्ठानं परंपरा च। तत्र यजुर्वेदे कृष्णः शुक्लः इति द्वौ भेदौ। तत्र कृष्णयजुर्वेदे 15 शाखाः 86 शाखाः शुक्लयजुर्वेदस्य।
आहत्य 100 यजुशाखाः तासु मुख्यतया इदानीं तिस्रः एव लभ्यन्ते। मैत्रायणी काठकशाखानां शनैः शनैः प्रचारः जायमानः अस्ति। सामवेदे अपि तिस्रः शाखाः उपलभ्यन्ते। अथर्ववेदे मुख्यतया एका एव शाखा लभ्यते, द्वितीया शाखा अपि शनैः शनैः प्रचारे आगमिष्यति। ऋग्वेदस्यापि मुख्यतया एका एव शाकलशाखा सर्वत्र प्रसिद्धा। कुत्रचित् बाष्कलशाखा अत्यन्तं लघुतया अल्पतया पठ्यते। अस्तु। तत्र वेदाध्ययनम् इत्युक्तौ आरण्यक उपनिषद ब्राह्मण सहितं मंत्राध्ययनम्। यतो हि मंत्र ब्राह्मणयोर्वेद नामधेयम्। ततश्च षडङ्गानि, तत्र शिक्षा, कल्पः, व्याकरणं, निरुक्तं, छन्दः, ज्योतिषम् इमानि अङ्गानि। शिक्षा विषये वयम् अभ्यासं कुर्मः। कल्पः नाम श्रौतसूत्राणि, गृह्यसूत्राणि, शुल्बसूत्राणि, धर्मसूत्राणि, चतुर्विधानि सूत्राणि भवन्ति। सर्वेषामपि सूत्राणां मूलं वेदः एव। वेदे यः विषयः तत्र तत्र भवति तस्य प्रयोगानुकूल्यार्थं प्रयोगानुकूलता भवेत्। तदर्थं क्रमशः लेखनं कल्पः इति। गर्भाधान प्रभृति विवाहपर्यन्तं गृह्यसंस्काराः इति वदामः। तदर्थं गृह्यसूत्राणि। नित्यनैमित्तिक आचरणेषु धर्मसूत्राणि, किं विहितं किं निषिद्धम् इत्यादि। शुल्बसूत्रेषु तावत् कुण्डस्य, मण्डपस्य, वेद्याः पात्राणां निर्माणं, स्वरूपं, द्रव्यं, सः सर्वोपि विचारः तत्र भवति। मुख्यः यज्ञः श्रौतसूत्रेषु एव वर्णितो भवति। तत्र च सत्रिभिर्वेदैः इति महर्षि आपस्तम्भः वदति। त्रिभिः वेदैः यज्ञः सिद्ध्यति। अग्निहोत्रं यजुर्वेदेन, इष्टिः ऋग्वेद यजुर्वेदाभ्यां। तत्र यज्ञः इत्युक्तौ अग्निष्टोम प्रभृति अग्रे ये भवन्ति। एकाः क्रतवः, अहीनक्रतवः, सत्राणि। तत्र हौत्रं ऋग्भिः भवति, आध्वर्यवं यजुर्भिः सिद्ध्यति, औद्गात्रं सामभिः भवति। सूत्रेषु यथा महर्षि आश्वलायनः स्वकीय श्रौतसूत्रे नाम कल्पे हौत्र प्रयोगं निर्दिशति। होता किं किं कुर्यात्, कथं कुर्यात्। आपस्तम्भः, बौधायनः, सत्याषाढः,
कात्यायनः एवं अन्येपि अनेके सन्ति। एते मुख्याः। एतेषां सूत्रेषु अध्वर्युप्रयोगः मुख्यतया निर्दिष्टः अस्ति। अध्वर्युः नाम यः यज्ञस्य मुख्यः नेता भवति। अनन्तरं उद्गाता सामगानेन यज्ञं निर्वहति। तदर्थं तत्र कानिचन वैशिष्ट्यानि सन्ति। ताण्ड्यमहाब्राह्मणम् अस्त्येव, मानवादिसूत्राणि अपि सन्ति, किञ्च 8 ब्राह्मणानि भवन्ति, येषु अनेके विषयाः गृह्य श्रौतविषयाः वर्णिताः भवन्ति। एतत् सर्वम् आहत्य कल्पः कल्पः कल्पं कल्पमिति वक्तव्यं वा कल्पः इति वक्तव्यम्? अस्तु अस्तु साधु। पुनः अथर्ववेदस्य शान्तिकादिषु विनियोगः, तदर्थं तत्सम्बन्धि कल्पः अपि सम्बद्धः कल्पः अपि पृथक् भवति। तद्वितीयमङ्गं व्याकरणं प्रसिद्धम्। अत्र मत्पुरतः ये उपविष्टाः भवन्तः सर्वे भवत्सु प्रायः सर्वे व्याकरणं पठन्ति, इच्छन्ति, व्याकरणे श्रद्धालवः इति अहं मन्ये। संस्कृतभारत्याः एषः विशेषः यत् व्याकरणे जनानां रुचिः अधिका दृश्यते। संस्कृतभारतीजनेषु मीमांसायां वेदान्ते न्याये तावती रुचिः न दृश्यते, व्याकरणे एव अधिका रुचिः दृश्यते। आनन्दस्य विषयः उत्तममेव। व्याकरणं किम् इति वक्तव्यं नास्ति, किञ्च प्रयोजनविषये यदि पश्यामः, रक्षोहागमलघ्वसन्देहार्थम् इति प्रयोजनानि वदति महाभाष्ये पतञ्जलिः। तत्र रक्षणं कस्य? वेदस्य। तेन रक्षकदलीयं भवति व्याकरणं, न तु मुख्यम् इति यदि सर्वे सम्यक्तया अवगच्छेयुः तर्हि वरमिति। यतोहि मुख्या विद्या का इत्युक्तौ वेदविद्या। वेदस्य अङ्गमस्ति व्याकरणं, न तु प्रधानम्। अंगांगी भावं वयं जानीमः खलु। व्याकरणम् अंगित्वेनैव बहवः जानन्ति, पठन्ति, इच्छन्ति। व्याकरणस्य अभ्यासः वेदांत बोधार्थं, धर्मार्थं भवेत्। तदर्थं व्याकरणम् अध्येयम्। अस्तु, अग्रे व्याकरणं मुखस्थाने भवति। निरुक्तं
निरुक्तम् एकं विशिष्टं शास्त्रं तदपि अंगमेव। निरुक्तं श्रोत्रम् उच्यते। वेदस्य श्रवणेन्द्रियं निरुक्तम्। समाम्नाय समाम्नातः सव्याख्यातव्यः इति महर्षि यास्कः आरभते। अहं तत्र तत्र वदामि, अत्रापि पुनः वदामि, यथा भवन्तः सर्वे श्रद्धया प्रेम्णा व्याकरणं पठन्ति, कृपया निरुक्तशास्त्रे अपि सर्वेषां प्रवेशः, परिचयः, प्रीतिः भवतु। निरुक्तशास्त्रविषये महती उपेक्षा शतकेभ्यो वा सहस्रेभ्यो वा वर्षेभ्यः जायमाना इति अहं न जानामि। किंच ये निरुक्तं पठन्ति ते सर्वे एवमेव अनुभवन्ति। इदानीं 12 वा 14 वा परिशिष्टेन सह निरुक्तशास्त्रं प्रसिद्धमस्ति। तत्र काण्डत्रयं निरुक्तं काण्डं, नैगमं काण्डं, दैवतकाण्डमिति। किंच तावता निर्वचनं पर्याप्ततया सम्पन्नं वा तर्हि नास्ति। ततः परं पुनः अन्य साधनैः विचारः कर्तव्यो भवति। अतः निरुक्तशास्त्रे परिश्रमः भवेत्। निरुक्तशास्त्रविषये किमर्थं वदामि, एकम् अन्यत् तत्र कारणं वदामि। कस्यापि विषयस्य मुख्यतः विधिनिषेधविषये अत्र को विधिः, अत्र किं निषिद्धम्, यदा निर्णयः कर्तव्यो भवति तदा परिषद् भवेत्। परिषद्द्वारा निर्णयः कर्तव्यः इति वदति। परिषत् स्वरूपं यत् शास्त्रेषु बोधितमस्ति तत्र वदन्ति एकः नैरुक्तः अवश्यं तत्र भवेत्। निरुक्तशास्त्रवित् यस्यां परिषदि नास्ति सा परिषत् निर्दुष्टं धर्मं वक्तुं न प्रभवति। तादृशं महत्त्वम् अस्ति निरुक्तस्य। अस्तु, श्रोत्रस्थानीयं व्याकरणम् इव दृश्यते निरुक्तम्। व्याकरणाध्ययन निरुक्ताध्ययनं समाप्तम् इति केचन चिन्तयन्ति। किंच यदि निरुक्ते प्रविशामः तर्हि अवगम्यते पृथगेव तच्छास्त्रम्। ततः परं छन्दः महर्षेः पिङ्गलस्य मयरसतजभनलगसंमितं भ्रमति वाङ्मयं जगति यस्य स जयति पिङ्गलनागः शिवप्रसादाद् विशुद्धमतिः त्रिगुरं विद्धिमकारं लघवादिसमन्वितं यकाराख्यम् इत्यादि छन्दशास्त्रं। तत्र लौकिकं छन्दः, वैदिकं छन्दः एवं प्रधानतया द्वेधा दृश्यते। ये कवयः तेषां कृते तत् अत्यन्तम् आधारभूतं भवति। ततश्च ये याज्ञिकाः तथैव ये अध्यापकाः
वेदाध्यापकाः तेषां कृते अपि छन्दसां ज्ञानम् अत्यन्तम् आवश्यकम् उपकारकं भवति। छादयन्ति हवा एनं छन्दांसि पापात् कर्मणः यस्याङ्गस्याञ्चित् दिशि कामयते तच्छन्दसां छन्दस्त्वम् इति आरण्यके आगच्छति। छादयन्ति हवा एनं छन्दांसि पापात् कर्मणः। अस्तु, तदनन्तरं ज्योतिषशास्त्रम्। ज्योतिषशास्त्रे अपि इदानीं लोके तादृशी एव स्थितिः अस्ति। स्वतन्त्रतया ज्योतिषशास्त्रम् इति कृत्वा पठन्ति, पाठयन्ति, प्रचारयन्ति, किञ्च तदपि वेदाङ्गमेव। अङ्गत्वेन तस्य ग्रहणं भवेत्, न तु स्वातन्त्र्येण। तत् प्रधानमङ्गमिति अस्तु, यतोहि ज्योतिषाम् अयनं चक्षुः, नेत्रस्थानीयं दर्शनं। स्कन्धत्रय युतं भवति तच्छास्त्रं, यत्र गणितं, होरा, संहिता अथवा सिद्धान्तः एवं त्रयः मुख्याः भागाः भवन्ति। अस्तु, वराहमिहिरात् पूर्वम् अनेके ग्रन्थाः सन्ति। तत्र पराशरस्य गर्गस्य च ग्रन्थाः प्राचीनाः इति सामान्यतया शृणुमः। वेदाङ्गज्योतिषमिति यदस्ति तत्र कश्चन लगधः इति महर्षिः, तस्य ज्योतिषमस्ति। अग्रे सः एव विषयः। एतेषां षण्णामपि वेदाङ्गानाम् अनेके ग्रन्थाः सन्ति, एकः एव ग्रन्थः इति नास्ति। केवलं निरुक्ते तादृशी स्थितिः अस्ति, छन्दसि अपि प्रायः तादृशी एव स्थितिः। मुख्यः ग्रन्थः एकः एव। किञ्च शिक्षा इति एकं शास्त्रं, यत्र षण्णां विचारः, यथा वयम् आरम्भे वर्णः, स्वरः, मात्रा, बलं, साम, सन्तानः, शताधिकाः शिक्षाः सन्ति इति प्रसिद्धिः। शतशिक्षाग्रन्थानां प्रकाशनं हरियाणा प्रान्ततः पूर्वम् आसीत्। इदानीं सः ग्रन्थः लभ्यते वा न जानीमः। तथैव ज्योतिषशास्त्रे अपि अनेके ग्रन्थाः सन्ति। प्रत्येकस्याः शाखायाः अपि ज्योतिषं भिन्नं। यथा शिक्षाः, यथा व्यासशिक्षा इति या अस्ति सा मुख्यतया तैत्तिरीयशाखा संबन्धिनी एव। यथा याज्ञवल्क्यशिक्षा इति या अस्ति सा मुख्यतया माध्यन्दिनी शाखा संबन्धिनी एव। नारदशिक्षा इति अस्ति सा प्रधानतया सामवेदसम्बद्धा एव। किञ्च बह्व्यः शिक्षाः सामान्याः इति वदामः, यासां सर्वत्र संग्रहः भवति। तासु एका मुख्या शिक्षा अस्ति पाणिनीयशिक्षा।
यतो हि व्याकरणमपि पाणिनेः अस्ति इति कारणेन पाणिनीयशिक्षा इत्युक्तौ सर्वेषां सहजतया तत्र प्रीतिः भवति। पाणिनीयशिक्षा इति ऋग्वेदसम्बन्धिनी शिक्षा इत्यपि लोके काचन प्रसिद्धिः अस्ति। किञ्च केवलं ऋग्वेदस्य एव अत्र अंशाः इति नास्ति, अन्यच्च ऋग्वेदस्य कृते एषा एव शिक्षा इत्यपि नास्ति। ऋग्वेदे अन्याः शिक्षाः सन्ति, अनया शिक्षया अन्यवेदाध्ययने अपि वेदम् अतिरिच्य संस्कृतवाङ्मये अपि इयं शिक्षा उपयोगाय सिद्ध्यति। किञ्च अनेके अंशाः तादृशाः सन्ति शिक्षायां, पाणिनीयशिक्षायां, येषां सम्बन्धः केवलं वेदेन सह एव भवति। अस्तु, सामान्यतया आदौ कथितं पुस्तकं सर्वेषां हस्ते अस्ति। अस्माकं तु बाल्ये उपनयनात् प्राक्, यथा इदानीं वयं वदामः, बालकः यदा आरम्भे पठति, किं पठति तर्हि शुक्लाम्बरधरं श्लोकं पाठयन्ति, शान्ताकारं भुजगशयनं पाठयन्ति। वैदिकसम्प्रदाये बालकस्य प्रथम अध्ययनं भवति स्म पाणिनीयशिक्षा। अस्माकं प्रान्ते तादृशी। तदानीं केवलं कण्ठस्थीकरणं, उपनयनात् पूर्वं किम् अध्येतुं शक्यते तर्हि शिक्षाध्ययनं शक्यते, ज्योतिषस्य, छन्दसः एव। मुख्यतया वेदाध्ययनकर्तॄणां षडङ्गाध्ययनम् इति यत् प्रसिद्धमस्ति, तत्र यथावत् कण्ठस्थीकरणं, धारणं, सः एव मुख्यतया अध्ययनस्य विषयः अस्ति। किञ्च अर्थतः ज्ञानम् एव प्रधानम् अध्ययनं। तेन विना प्रयोजनं न सिद्ध्यति। अतः तदेकं कारणम्। अन्यच्च अत्र वयं सर्वे प्रौढाः, पुनः अस्माकं तु वेदाध्ययनेन सह साक्षात् प्रयोजनं नास्ति, संस्कृतवाङ्मयेन सह साक्षात् प्रयोजनमस्ति। अतः वयम् अर्थज्ञानपुरस्सरमेव अस्य चिन्तनम् आरभामहे। मूलस्य पठनम् अनन्तरम् अर्थचिन्तनम् एवं क्रमेण गच्छामः। एतावत्पर्यन्तम् अहम् एकः एव वदन् अस्मि, किञ्च तथा आवश्यकं नास्ति। येषां पूर्वपरिचयः अस्ति, येषां वक्तुम् इच्छा अस्ति, ते अपि वदेयुः, अग्रे आगच्छेयुः। वयं सर्वे मिलित्वा शनैः शनैः अग्रे गच्छामः। गतवर्षे जाह्नवी शिबिरे
किं पाठयन्ति तर्हि विकल्परूपेण प्रेमकुमार महोदयः शिक्षां पाठयति वा अस्तु इति मया अङ्गीकृतम्। गतवर्षे आगन्तुम् अशक्तः, अस्मिन् वर्षे कथञ्चित् आगमनं सम्पन्नम्, आगतः इदानीम् अत्र। सप्ताहद्वयात् प्राक् सम्भाषणावसरे अस्मिन् वत्सरे तत्र मया किं कर्तव्यं तदेव पाठयतु, महोदयः आगतः। एषः एव प्रेरकः, शिक्षां पाठयतु इति। अतः वयं पाणिनीयशिक्षां पठितुम् अत्र सर्वे उपस्थिताः उपविष्टाः। केवलं मूलस्य पठनेन अधिकः बोधः कष्टाय एव। अतः इदमेकम् उत्तमं व्याख्यानम् इति स्वीकृतमस्ति। भवतां परिचये इतोपि अन्यानि उत्तमानि व्याख्यानानि सन्ति चेत् कृपया तानि अपि प्रकाशयन्तु, तत्रत्यान् विचारान् अपि प्रकटीकुर्वन्तु इति निवेदनम्। अथ शिक्षां प्रवक्ष्यामि। पाणिनीयं मतं यथा शास्त्रानुपूर्वं तद्विद्यात् यथोक्तं लोकवेदयोः प्रसिद्धमपि शब्दार्थम् अविज्ञातमबुद्धिभिः पुनर्व्यक्तीकरिष्यामि वाच उच्चारणे विधिम् त्रिषष्टिश्चतुष्षष्टिर्वा वर्णाशम्भुमते मताः प्राकृते संस्कृते चापि स्वयं प्रोक्ता स्वयंभुवा स्वरा विंशतिरेकश्च स्पर्शानां पञ्चविंशतिः यादयश्च स्मृता ह्यष्टौ चत्वारश्च यमा स्मृताः अनुस्वारो विसर्गश्च कः पौचापि पराश्रितौ दुष्पृष्टश्चेति विज्ञेयः लुकारः प्लुत एव च। अस्तु, व्याख्याने पुरस्सरं पठामः वा? तर्हि एकमेकं वाक्यं क्रमशः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। दुःखत्रयपराहत अविवेकिनः दुःखत्रयनिवृत्तिकारणं कामयमाना नानाश्रुतिस्मृतीतिहासपुराणेषु ब्रह्मज्ञानम् एव तदुपायम् आकलयां बभूवुः। अवगतं खलु? अग्रे अग्रे कः पठति? मया आरम्भः कृतः एवं तत्प्राप्तिहेतुमपि पन्थानं जिज्ञासमानाः परमकारुणिकं पाणिनि मुनिम् उपसेतुः। सर्वं यत्र आवश्यकं तत्र
विचारं कुर्मः अथवा अग्रे गच्छामः। अग्रे पाणिनि मुनि पाणिनिर्मुनिः वेदाध्ययनं वेदाध्ययनं ब्रह्म साक्षात्कार प्राप्तये परमः पन्था इति निधाय वेदाध्ययनञ्च साध्यम् इति च आकलय्य प्रणेतु कामः तेषाम् अवधानाय प्रतिजानीते। अग्रे हाँ वदतु। एतावत् सर्वम् अवगतं खलु? अत्र विशदीकरणम् आवश्यकं वा? अस्तु। नारायण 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 नारायण। दुःखत्रयं नाम आधिदैविकम् आधिभौतिकम् आध्यात्मिकं तेन पराहतः विवेकः तत्कारणेन उत्पन्नः अविवेकः। इदानीं दुःखनिवृत्तिम् इच्छन्ति। तत्र श्रुतिषु स्मृतिषु पुराणेषु सर्वत्रापि दुःखनिवृत्तेः उपायः ब्रह्मज्ञानम् इति ते प्रतिपादितवन्तः। सर्वेषामपि दुःखानां निवारणार्थं ब्रह्मज्ञानम् एकः एव उपायः इति सर्व वेद शास्त्र पुराण इतिहास स्मृत्यादीनां सिद्धान्तः तात्पर्यम् इति अस्य कथनम्। तथैव सम्प्रदायः अपि महात्मनाम् अनुभवश्चापि तादृशः एव। दुःखनिवृत्तये नान्यः पन्थाः ब्रह्मज्ञानमन्तरा। अस्तु। तत्प्राप्तिहेतुमपि पन्थानं जिज्ञासमानाः परमकारुणिकं पाणिनिं मुनिम् उपसेदुः। तर्हि तद् ब्रह्मज्ञानं कुत्र लभ्यं? ब्रह्मज्ञानप्राप्तये अनेके जनाः ये जिज्ञासमानाः मार्गं जिज्ञासमानाः पाणिनिसमीपम् आगतवन्तः। महर्षिः पाणिनिः अत्यन्तं करुणामयः, तदर्थं परमकारुणिकः इति। पाणिनिः परमकारुणिकः। पाणिनिं मुनिम् उपसेदुः। तर्हि पाणिनिमुनिम् उपसेदुः इत्यस्य तात्पर्यं लाहोर् नगरं गतवन्तः इति। तत्रत्यः खलु सा पाणिनेः भूमिः। इदानीम् इस्लामाबाद् लाहोर् इत्यादि यदस्ति सा सर्वा महर्षेः पाणिनेः भूमिः। अस्तु। यदा सर्वे आगतवन्तः प्रणम्य उपविष्टाः। अथ अनन्तरम् अग्रे पाणिनिः मुनिः वेदाध्ययनं ब्रह्मसाक्षात्कारप्राप्तये परमः पन्थाः इति हृदि निधाय ब्रह्मसाक्षात्कारप्राप्तिः वेदाध्ययनेन एव इति मनसि कृत्वा ब्रह्मसाक्षात्कारात्
दुःखत्रय निवृत्तिः नाम व्याख्याकारः एवं करोति दुःखितः जनः दुःखनिवृत्तये शास्त्रं पठति तर्हि दुःखनिवृत्तये शास्त्रं कथम् उपकरोति इति दर्शयति परम्परया। तर्हि ब्रह्मसाक्षात्कारप्राप्तिः वेदाध्ययनमन्तरा न सिद्ध्यति तच्च वेदाध्ययनं शिक्षाध्ययनेन विना न शक्यते असंभवं वेदाध्ययनं च शिक्षाध्ययनसाध्यं नाम शिक्षाध्ययनं भवति चेदेव वेदाध्ययनं सिद्ध्यति इति च आकलय्य सम्यक् निर्णीय शिक्षां प्रणेतु कामः अस्तु तर्हि आदौ परमप्रयोजनं किं दुःखनिवृत्तिः तदर्थं शिक्षाशास्त्रं प्रारभते तेषाम् अवधानाय प्रतिजानीते तान् सर्वान् अभिमुखीकर्तुम् आरम्भे अथ पदं प्रयुक्तवान् अथ शिक्षां प्रवक्ष्यामि तर्हि अथ नाम अनन्तरं तर्हि कस्यानन्तरम् एवं दुःखनिवृत्तिकामाः ये जिज्ञासमानाः समीपम् आगताः पृष्टवन्तः तेषां दुःखनिवृत्त्यर्थं वेदाध्ययनम् उपायः तच्च शिक्षासाध्यम् अतः शिक्षां प्रवक्ष्यामि इति। अग्रे पठ। अत्र पूर्वार्थेन पाणिनीयशिक्षेति ग्रन्थनाम निर्दिशितः तत्पूर्वमस्ति खलु अथेति अधः तत्र पदस्य एकैकस्य तत्तु अग्रे अस्ति तत्पूर्वं अथ शब्दः आनन्तर्ये शिष्य जिज्ञासानन्तरं पाणिनीयं मतं यथा पाणिनीयमतमाश्रित्य शिक्षां नाम शिक्षानामकं वेदाङ्गं प्रवक्ष्यामि कथयिष्यामि। अलं महोदय तत् प्रणयनं प्रोक्तं समानं सानुभूतं तत्प्रवर्तते प्राप्तं अस्तु अग्रे अत्र पूर्वार्धेन पाणिनीयशिक्षेति ग्रन्थनाम निर्दिशतः आचार्येण विषयो निर्दिष्टः। अस्तु अग्रे शास्त्रानुपूर्वं तद् विद्यादित्यनेन ग्रन्थस्य प्रामाणिकत्वं ध्वनितम् अलम् अग्रे यथोक्त विद्यादिना लोकवेद विरुद्धत्वं निरस्तम् उत्तमम् अग्रे प्रणयनं यत्तमिति वाच्यं अस्याः सर्ववेदोपकारकत्वात् अग्रे अस्तु अग्रे प्रणयनात् प्रागेव तत्तत् वर्णानां
ज्ञानस्य ज्ञानं प्रेक्षावताम् प्रेक्षावताम् अनुभवसिद्धि सिद्धम् इति तैः शिक्षान जिज्ञास्याः जिज्ञास्या जिज्ञास्या मन्दमिति मंदमतिभिः मंदमतिभिः अपि न जिज्ञास्या न जिज्ञास्या अभिदिते हम्म जिज्ञासानुदायात् जिज्ञासानुदयात् जिज्ञासानुदयात् जिज्ञासा अनुदयात् जिज्ञासायाः अनुदय जिज्ञासानुदयात् अग्रे शांकर भाष्ये जिज्ञासितुमिति अग्रे एवञ्च जिज्ञासुविरहात् शिक्षाप्रणयनं व्यर्थमित्याकलय्य समाधातुकामः आह। समाधातु कामः आह हाँ ठीक है अस्तु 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 तर्हि एतावत् सर्वम् अवगतम् हाँ वदतु ज्ञातुमिच्छा जिज्ञासा हाँ हाँ अच्छा अच्छा किं वक्तम् अस्तु अस्तु अत्र ते किं वदन्ति नाम व्याख्याकाराणां शास्त्रकाराणां काचन रीतिः भवति पाठनस्य लेखनस्य अभ्यासस्य यत्र वयं प्रवृत्ताः तत् योग्यं वा तद् आवश्यकं वा इति आदौ प्रश्नं कृत्वा तस्य समाधानं वदन्ति तस्य योग्यत्वं साधनीयं यदि तत् उपयोगाय नास्ति तर्हि किमर्थं व्यर्थोऽयं प्रयत्नः यतोहि एकं सामान्यवाक्यं प्रसिद्धमस्ति खलु प्रयोजनमनुद्दिश्य न मन्दोऽपि प्रवर्तते ततश्च गुरवः बालकान् पाठयन्ति न कुर्यान् निष्फलं कर्म न कुर्यात् निष्फलं कर्म यस्य कर्मणः फलं नास्ति तस्मिन् कर्मणि प्रवृत्तिः वा तत्र श्रमः वा व्यर्थः अतः आदौ फलं विज्ञाय अनन्तरं तत्र कर्म भवेत् तर्हि अत्र कथम् इति स्थूणानिखननन्यायेन दृढीकरोति किं वदति ननु आदौ किं कथितं शास्त्रानुपूर्वं तद्विद्यात् इति कथनेन एषः ग्रन्थः प्रामाणिकः इति सूचितं ध्वनितं यथोक्तम् इति पदं तत्र मूले अस्ति यथोक्तं लोकवेदयोः यथोक्तम् इति पदेन लोकविरुद्धं वेदविरुद्धम् अस्मिन् ग्रन्थे किमपि नास्ति इति सूचयति पुनः किम् अन्याः शिक्षाः न सन्ति वा एषा एव प्रथमा शिक्षा वा अस्मिन् विषये किञ्चित् विचारयामः महोदय तत्र षण्णामपि वेदाङ्गानां ग्रन्थाः सन्ति
तर्हि ग्रन्थकाराः सन्ति, लेखकाः सन्ति। यथा व्याकरणं, पाणिनीयं व्याकरणं वयं वदामः इत्यस्य अर्थः सामान्यतया कः भवति? पाणिनेः पूर्वं व्याकरणं नासीत्, यतोहि पाणिनिः प्रथमः वैयाकरणः। पिङ्गलात् पूर्वं छन्दः नासीत्। एवं इदानीं यादृशी दृष्टिः, यादृशं चिन्तनं, यथा न्यूटन् विषये वदन्ति तथैव वदन्ति खलु। तर्हि तद्विषये यदि चिन्तयामः, शास्त्रसिद्धान्तः एवमस्ति, वेदः अपौरुषेयः नित्यः, तस्य च नित्यत्वम् अपौरुषेयत्वम् अङ्गैः सह अङ्गानि अनन्तरम् उत्पन्नानि, आदौ केवलं मूलम् उत्पन्नम्, अङ्गी जननं पूर्वम् आसीत्, अङ्गानां जननम् अनन्तरम् इति व्यवहारे कुत्रापि अस्ति वा, दृश्यते वा? किमपि भवति, जायते, तर्हि तत् अङ्गैः सह एव जायते। सः अपि आदौ साङ्गः, अनन्तरम् अनङ्गो जातः। तथा समक्षन्दः ता मनोभवं पिनाकिना भग्नमनोरथा सति। तत्र सः पूर्वम् अनङ्गः न, अनन्तरम् अनङ्गः। अङ्गानां नाशो जातः। किञ्च कामस्तु सर्वेषां हृदि स्वभावतः भवत्येव। सो कामयत एकोऽहं बहुस्यां प्रजायेयं, तत्रैव कामः। नासिनी अपि कामस्तदग्रे समवर्तताधि मनसोरेतः प्रथमं यदासीत्। अस्तु, इमानि सर्वाणि अपि अङ्गानि, शिक्षा, व्याकरणं, निरुक्तं, छन्दः, ज्योतिषं, कल्पः, इमानि सर्वाणि अपि अङ्गानि वेदेन सह नित्यानि एव, अनादीनि एव। यथा गीतायां वयं पठामः, अव्यक्तादीनि, व्यक्तमध्यानि, अव्यक्तनिधनानि। तेषां व्यक्तीकरणं पुरुषविशेषद्वारा कालविशेषे सम्पन्नं। तदारभ्य तस्य नाम्ना तत् प्रसिद्धम् अभवत्। किञ्च सर्वाणि अपि अङ्गानि नित्यानि एव। तर्हि कुत्र आसन् अङ्गानि? वेदे एव। अतः एव केचन वदन्ति वेदस्य भाष्यमपि वेदः एव। वेदाङ्गानि वेदे एव निक्षिप्तानि सन्ति। किञ्च दुग्धे विद्यमानं सर्पिः संस्कारेण, एकेन संस्कारेण अपि न भवति, अनेकैः संस्कारैः यथा साधितं भवति, दृग्गोचरं भवति, उपयोगाय भवति। आदौ तस्य उष्णताकरणं, ततः आतञ्चनं, ततः मथनं, ततः नवनीत पृथक्करणं, ततः नवनीतस्य पुनः पाचनम्, अन्ते दृश्यते घृतं। किञ्च घृतम् अस्ति कुत्र? दुग्धे एव।
अन्यतः नागतम्। तथा पाणिनिर्वा भवतु यास्को वा भवतु आपस्तंभो वा भवतु सर्वेपि ऋषयः यथा वेदं ज्ञातवन्तः आदौ ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः तदर्थं तत्र वेदगर्भ इति संबोधनं। मा वेदगर्भगास्तन्द्रीः सर्गमुद्यममावः, वेदगर्भ इति संबोधनं। अस्त्येव ग्रंथरूपेण पृथग्वाक्यरूपेण तस्य पृथक्करणम् एते ऋषयः कृतवन्तः। ऋषीणां कार्यं तादृशं कार्यमेव, न तु नूतनतया। यतो हि ज्ञानं नित्यं, केचन तु शब्दः अपि नित्यः इति वदन्ति। शब्दस्य नित्यत्वविषये महान् विचारः। यदि शब्दः अपि नित्यः तर्हि नूतनं किं वा भवेत्? विद्यमानस्य एव प्रकाशनम्। अतः इमानि सर्वाणि अङ्गानि वेदे एव संक्षेपेण सन्ति, तेषां विस्तारः ऋषयः कृतवन्तः। अतः एव आरम्भे मया तत् तैत्तिरीयोपनिषद्वाक्यम् उद्धृतम्। शिक्षां व्याख्यास्यामः वर्णस्वरः मात्राबलं सामसन्तानः इत्युक्ते शिक्षाध्यायः समाप्ता शिक्षा। समाप्ता शिक्षा नाम ऋषीणां कृते तावत् पर्याप्तम्। 6 पदानि सन्ति: वर्णः, स्वरः, मात्रा, बलं, सामः, सन्तानः। एतेषां षण्णां यः विचारः सा शिक्षाशास्त्रस्य मर्यादा, शिक्षाशास्त्रस्य विषयः। तस्य मूलं वेदे एव, अतः नित्यत्वम्। अस्तु। एवं रीत्या चिन्तयामः चेत् व्याकरणशास्त्रम् शास्त्रं तैत्तिरीयोपनिषदौ एवं रीत्या कस्मिन् वेदे तत्र व्याकरणशास्त्रं निरुक्तं, कुत्र कस्मिन् वेदे आगच्छति, सामवेदे आगच्छति वा कुत्र, नो चेत् अन्येषु वेदेषु सन्ति वा इति। उत्तमम् उत्तमम् उत्तमोऽयं प्रश्नः। एकं निदर्शनं मया दत्तम्। अस्य अर्थः शिक्षा अपि केवलं तत्रैव अस्ति इति मा चिन्तयतु। वयम् अत्यन्तं लघुतया एव वेदं पठामः, जानीमः। वेदात् एकं वचनम् अस्माभिः दृष्टम्। एवं शिक्षाविषये अपि अन्यान्यस्थलेषु वेदे विचाराः सन्ति। तथैव व्याकरणविषये अपि एकस्मिन् स्थले इति न, तत्र तत्र बहुत्र व्याकरणस्य मूलम् अस्ति। व्याकरणेन यद्यत् कार्यं सिद्ध्यति तत् कार्यं कथं भवति इति प्रथम गुरुः वेदः एव। तद्विषये कश्चन ग्रन्थः मया दृष्टः, प्रायः 80 वर्षेभ्यः प्रागिति मन्ये। कश्चन महापण्डितः चेन्नैनगरे आसीत्, ते लिखितवन्तः। तस्मिन् ग्रन्थे ते सर्वं दर्शितवन्तः। व्याकरणं कुत्र अस्ति, निरुक्तं कुत्र अस्ति, ज्योतिषं कुत्र अस्ति वेदे इति। अरुणपाठं पठति वा? अरुणप्रश्नं तद्भवतु, कुत्र अस्ति इति अन्यः प्रश्नः। अरुणप्रश्नं जानाति। कश्यपः पश्यको भवति, पठितं वा, श्रुतं वा? अस्तु। कश्यपः एकः ऋषिः,
केवलं व्याकरणज्ञानेन कश्यप इति पदस्य शब्दस्य व्युत्पत्तिः वा साधुत्वं वा साधयितुं शक्यते वा? तत्र को धातुः, का प्रक्रिया, कोऽर्थः? अत्र वैयाकरणाः उपविष्टाः, वदन्तु। तादृशः धातुः नास्ति। अतः तस्य निदर्शनं वेदः एव करोति। अस्तु, कश्यपपदम् असाधु इति वक्तुं शक्यते वा? तेनापि महती हानिः। पाश्चात्याः तथापि वक्तुम् अर्हन्ति, किञ्च भारतीयानां कृते तदपि क्लेशाय। यतोहि अत्र काश्यपाः अपि बहवः भवेयुः। सर्वापि भूमि काश्यपी इति अस्माकं विश्वासः। तर्हि वेदः वदति कश्यपः पश्यको भवति। दृशपश्य धातुः सः प्रसिद्धः, पश्यति। पश्यति इत्यस्यैव कश्यपः इति जातं। पश्यकः, पश्यकः इत्यस्य कश्यपः इति जातं। कथं जातम्? तथापि अक्षराणां यत् स्थानपरिवर्तनं तत्र इदमित्थतया वक्तुं न शक्यते। वेदः बोधयति, अतः तस्य साधुत्वम्। अस्तु, एवं निरुक्तविषये अपि ज्योतिषविषये अपि यथा नक्षत्रेष्टिं बहवः जानन्ति, पठन्ति, अग्निर्दः पातु कृत्तिकाः इत्यादि। तर्हि नक्षत्राणां विषयः अस्ति। यान्येव देवनक्षत्राणि, देवनक्षत्राणि इति यमनक्षत्राणि इति विभागः वेदेन दर्शितः। यानि देवनक्षत्राणि तेषु दैवकार्यं कर्तव्यम्, यानि यमनक्षत्राणि तानि वर्जनीयानि दैवकार्ये। ज्योतिषस्य मूलं वेदे एवं बहुधा बहुत्र दृश्यते। तथा बहूनां परिचितः एकः नवो नवो भवति। नवो नवो भवति जायमानः अह्नां केतुः उषसाम् एत्यग्रे भागं देवेभ्यो विदधाति आयन् प्रचन्द्रमा स्थिरते दीर्घमायुः। अत्र ज्योतिषस्य मूलं दृश्यते, आधारः दृश्यते। ज्योतिषं वेदे अस्ति इति निदर्शनाय एवं मन्त्राः सन्ति। जायमानः सन् नवो नवो भवति। चन्द्रमाः, चन्द्रमा जायते पुनः, सूर्य एकाकी चरति, चन्द्रमा जायते पुनः, पुनः पुनः जायते। अस्तु, सूर्यः अपि पुनः पुनः जायते, किञ्च सूर्यः पुनः पुनः नवः न भवति। किञ्च चन्द्रमाः प्रतिनित्यं नवो नवः भवति। अद्य तद् चन्द्रमाः श्वः न भवति, नवो नवो भवति। अह्नां केतुः नाम निदर्शकः। केतुः नाम ज्ञानं, बोधः, येन बोधः भवति। अद्य किं दिनं, कथं ज्ञातं भवति? चान्द्रमानानुसारेण पश्यामः चेत् चन्द्रमाः यत्र भवति तदनुसारेणेव तिथयः भवन्ति। भागं देवेभ्यो विदधाति। अस्माकं सर्वोपि व्यवहारः तथैव अस्ति खलु। एकादशी आगता, ओहो उपोषणं, पूर्णिमा आगता, देव्याः आराधनं, पंचमी नागानां, षष्ठी स्कंदस्य, देवेभ्यः भाग,
यदि चंद्रमाः एवं तिथयः न कुर्यात् तर्हि एतेषां देवानाम् आराधनाय कालनिर्णयः अस्माभिः कथं कर्तुं शक्यः? कस्मिन् दिवसे देव्याः आराधनं, कस्मिन् दिवसे उपोषणं, कस्मिन् दिवसे गणेशस्य, एतत् सर्वं यतो हि चंद्रमाः तथा कालभेदं स्पष्टम् अकरोत्, अतः वयं तथा आचरामः। एतत् ज्योतिषस्य स्वरूपमस्ति वा न वा? एवं सर्वाणि अपि अङ्गानि मूलतः वेदे सन्ति। ऋषयः तान् पृथक् कृत्य क्रमशः दर्शितवन्तः। कल्पविषये मया आदौ कथितं, किञ्च सर्वेषामपि अङ्गानां सा एव स्थितिः तदाधारेण। अस्तु, तर्हि इदानीं समयः समाप्तः। एवम् अस्य लौकिकत्वं वैदिकत्वम् अस्ति। अन्याः शिक्षाः अपि सन्ति, तथापि इदम् आवश्यकं वा? ओम्, आवश्यकम्। यतो हि इयं शिक्षा सर्ववेदानाम् उपकारी। तदर्थं वचनं प्रदर्शितं। वयं सर्वे जानीमः काणादं पाणिनीयं च सर्वशास्त्रोपकारकं। किञ्च तत्र अस्माकं दृष्टिः भवति पाणिनीयम् इत्यस्य अर्थः व्याकरणमित्येव। शिक्षा अपि पाणिनीया, तर्हि इदमपि पाणिनीयमेव खलु शिक्षाशास्त्रम्। अतः सर्ववेदोपकारकं तादृशमिदं शास्त्रमिति कृत्वा वयम् अग्रे यथामति संक्षेपतः अभ्यासं कुर्मः। जयतु भारतं, जयतु संस्कृतम्। प्रातिशाख्याः इति वदन्ति, ते अपि वेदे एव अन्तर्भूताः वा? प्रातिशाख्यम् इत्यस्य अर्थः पृथक् शास्त्रमिति नास्ति। अत्यन्तं सूक्ष्माः अंशाः ये शिक्षायां न भवन्ति, तेषां तत्र संग्रहः। तत्रापि विशिष्य भवान् किञ्चित् जानाति इति वदामि। शिक्षायां केवलं संहितापाठस्यैव विचारः भवति। क्रमपाठस्य तथा च अष्टविकृतीनां पाठाः अत्र विचारिताः न भवन्ति। ततश्च अध्ययनविधिः, तत्तच्छाखागत रेफादिविशेषाः, सन्धिविशेषाः, स्वरविशेषाः ये शिक्षायां सर्वथा नोक्ताः भवन्ति, तदर्थं प्रातिशाख्यं। प्रातिशाख्यम् इत्युक्तौ शाखायाः शिक्षा शास्त्रं व्याकरणशास्त्रं च एवं साम्प्रदायिकानां ग्रहणम्। अवगतं वा? तत् पूर्वं यथा उक्तं मया, तत्र सपादे एकवादने अत्र मेलनं भवति, योगिन्या मेरीलैण्ड्